सर्वेभ्यो नमो नमः। मित्राणि, समय व्यवस्थापनं जीवने अस्माकं प्राथमिकता भवेत्, यतः तेन जीवनस्य स्तरनिर्माणं भवति। हितोपदेशकारः अस्मिन् विषये कथयति, काव्यशास्त्रविनोदेन कालो गच्छति धीमताम्, व्यसनेन च मूर्खाणां निद्रया कलहेन वा। अर्थात ये बुद्धिमन्तः जनाः सन्ति ते काव्येन शास्त्रचर्यया विनोदेन च स्वस्य कालयापनं कुर्वन्ति, किन्तु ये मूर्खाः ते व्यसनेन, निद्रया अथवा कलहेन कालनाशं कुर्वन्ति। मित्राणि, चिन्तयामः अस्माकं समयप्रबन्धः कीदृशः। अस्तु, नमो नमः।